वामम् वामगो सवितरद्याद्य सवितर्वामम् सवितर्वामम् वामगो सवितः सवितर्वाममुवु वामगो सवितः सवितर्वाममु वाममुवु वामम् वाममुष्वश्व उवामम् वाममुष्वः उभुष्वो दिवे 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 स्व उभुष्वो दिवे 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 श्वश्वो दिवे दिवे वामम् वामम् दिवे दिवे श्वश्वो दिवे दिवे वामम् दिवे दिवे वामम् वामम् दिवे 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 वाममस्मभ्यमस्मभ्यम् वामम् दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यम् वामम् वाममस्मभ्यगुम् सावीरस्मभ्यम् वामम् वाममस्मभ्यगुम् अस्मभ्यगुम् सावीरस्मभ्यमस्मभ्यगुम् सावीरस्मभ्यमित्यस्माभ्यम् सावीरिति सावी वामस्य वामस्य क्षयस्य वामस्य वामस्य क्षयस्य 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 हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेरया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया धिया धियाया धिया वामभाजो वामभाजो धियाया धिया वामभाजः वामभाजो वामभाजो धिया धिया वामभाजस्याम स्याम वामभाजो धिया धिया वामभाजस्याम वामभाजस्याम स्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः यामेति स्याम नुकम् विष्णोर्विष्णोर्नुकम् वीर्याणि वीर्याणि नुकम् विष्णोर्विष्णोर्नुकम् वीर्याणि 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 नुकन्नुकम् वीर्याणि प्रप्रवीर्याणि नुकन्नुकम् वीर्याणि वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचम् वोचम् प्रवीर्याणि वीर्याणि प्रवोचम् वोचम् प्रप्रवोचय्यो यो वोचम् प्रप्रवोचय्यः यो वोचम् वोचय्यः पार्थिवानि पार्थिवानि यो वोचम् वोचय्यः पार्थिवानि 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 यो यः पार्थिवानि विममे विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति ममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्थगुं सधस्थमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणः उत्तरविद्युत्तरम्
सधस्थम् विचक्रमाणो विचक्रमाणः सधस्थगुम् सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुम् सधस्थम् विचक्रमाणस्त्रेधा सधस्थमिति सधास्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगाय स्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः उरुगाय विष्णोर्विष्णोरुगाय उरुगाय विष्णोरराटम् विष्णोरुगाय उरुगाय विष्णोरराटम् उरुगाय इत्युरुगायः रराटगौरराटम् विष्णोर्विष्णोरराटमस्य शिरराटम् विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुम् रराटमसि विष्णोर्विष्णोरसि रराटगुम् रराटमसि विष्णोः